वसिष्ठो वामदेवस्य जावाने कण्वरूपकः संवर्तरूपो मौद्गल्यो मार्कण्डेयश्च काष्ठवः त्रिजटो कार्यरूपी च विशानातो महोदयः सर्वरूपः सर्वनाथो यतीश्वरः अश्विनी रूपी वैद्यपतिर्गलकण्ठो अम्बिकार्चितः चिन्तामणिः कल्पवृक्षो रत्नादिरुदधिप्रियः महाब्रह्माण्डरूपी च कालाग्निसमविग्रहः आधारशक्तिरूपी च कूर्मः पञ्चाग्निरूपकः एकः पशुदन्तो मेघचन्नो वृषाकः सेतोद्भवावो दिग्मान् दुर्वस्तस्रार्चितः पद्मनाभः समादस्य दशीर्षशतोदरः आवाहनको पञ्चवक्त्रो रक्षाख्यात्मरूपकः स्वर्णमण्डलसञ्चारी ज्ञानस्थितः शालिग्रामात्मको ज्ञातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पादतुष्टमाचम्यार्चितपादकः पञ्चामृतस्प्रियः सर्वो महाकीर्तिर्महाभुजः नामपूजावशेषज्ञः सर्वनामस्वरूपकः कूपितो दिव्य